नमः शिवाय। ओम नमो भगवते रुद्राय। श्री आदिगुरु शंकराचार्य विरचितं निर्वाण शतकं स्तोत्रम्। ओम नमः शिवाय। मनोबोधहंकार चित्ता निनाहम् न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायो चिदानन्दरूपः शियोऽहं शियोऽहम् चिदानन्दरूपः शियोऽहं शियोऽहम्। न च प्राणसंज्ञो न वै पञ्चवायो न वा शब्दधातुर् न वा पञ्चकोश न वा पाणिपादौ न चोपस्थपायो चिदानन्दरूपः शियोऽहं शियोऽहम्। न मे द्वेषरागौ न मे लोभमोहौ मदो नैव मे नैव मात्सर्यभाव न धर्मो न चार्थो न कामो न मोक्षः चिदानन्दरूपः शियोऽहं शियोऽहम् चिदानन्दरूपः शियोऽहं शियोऽहम्। न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदा न यज्ञा अहं भोजनं नैव भोज्यं न भोक्ता चिदानन्दरूपः शियोऽहं शियोऽहम् चिदानन्दरूपः शियोऽहं शियोऽहम्। न मृत्योर्न शङ्का न मे जातिभेदः पिता नैव मे नैव माता न जन्मा न बन्धुर्न मित्रं गुरुर्नैव शिष्यः चिदानन्दरूपः शियोऽहं शियोऽहम् चिदानन्दरूपः शियोऽहं शियोऽहम्। अहं निर्विकल्पो निराकाररूपो विभूत्वा च सर्वत्र सर्वेन्द्रियाणां न चाशाङ्गतं नैव मोक्तिर्न मेया चिदानन्दरूपः शियोऽहं शियोऽहम् चिदानन्दरूपः शियोऽहं शियोऽहम् चिदानन्दरूपः